ॐ नमो भगवते वासुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमिविदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैस्तैरनभ्यर्थितानभिः अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं चक्रवाणी ध्रुवमभिलषति व्यर्थम् अर्तिव्रजोऽयं सूर्यस्पर्धिकिरीटमूर्ततिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनासापुडं गण्ड्योदन्मकरापकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारपडल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्गारिपङ्गेरुकाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तव आर्तिच्छिदम् पडन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते भरत कथयन्तो गुणगदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितन् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करम् अपीच्छत् पूते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पातु तुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते दशकं 80 स्यमन्द उपाख्यानम् सत्राजिदस्त्वम् अद लुब्धवदर्कलब्धं दिव्यं शमन्दगमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भादिनूनं तस्यात्मजां त्वयि रतां छलदो विवोढुम् अदत्तं तं तुभ्यं मणिवर मनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्रापं मृगयाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कबीन्द्रस्तं हत्वा मणिमभि च बालाय ददिवान् शशंसु सत्राजित् गिरमनु जनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमभिगतो भूकविगुहां भवन्तम् अवितर्कयन्नत्तिवया स्वयं जाम्बवान् मुकुन्दः शरणं हि माङ्क इह रोधुमित्यालपन् विभोरकुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यदितभक्तचूडामणिं बुद्ध्वा दतेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन्नन्नुमाग सपदि च सत्राजिते मणिं प्रदाम् तदनु सकलु व्रीवालोलो विलोल विलोचनां दुहिततरमहो धीमान् भामान् गिरैव परार्पिताम् अददमणिना तुभ्यं लभ्यं समेत्य भवानभि प्रमुदितमनस्तास्यैवादामणिं गगनाशय व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाद कुरून् प्रयाते हि गान्धीनेयक्रदवर्म गिरा निपात्य सत्राजितं शतधनुर्मणिमार्जरार शोकात् कुरूनुपकदामवलोक्य कान्तां हत्वा द्रुतं शतधनुं समहर्षयस्तां रत्ने सशङ्ग इव मैथिलगेहमेत्य रामो गदां समशिक्षितदार्तराष्ट्रम् अक्रूर एष भगवन् भगवज्जित्तयैव सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरदो मणिमना हृतवान् पुनस्त्वं तस्यैव भूरिमुपदातुमिति ब्रुवन्ति भक्तत्वयि स्थिरतरस हि गान्धिनेयः तस्यैव कापदमदि कदमीश जाता विज्ञानवान् प्रशमनावाहनक मृत्युदीर्णं गर्वं ध्रुवं शमयितुं भवदा कृतैव यादं वयेन कृतवर्मयुधं पुनः समाहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विदिधाय तुष्यन् भामकुजान्तरशय पवनेशपायाः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द थैंक यू।